आनन्दं प्रशान्तजीवन् दर्शनं नमो नारायण नारायणं भरा हुआ है जो भावों से बहती उसमें रसधार है, वो नर नारायण है, वो नारी नारायणी है, जिनको सत्संग से प्यार है। क्योंकि तात स्वर्ग अपवर्ग सुख धरई तुला एक अंग, तुलनता ही सकल मिले जो सुख लव सत्संग। इसलिए सत्संग में आइए, तज ममता और अभिमान, जो जो पग आगे बढ़े कोटिन यज्ञ समान। सनातन धर्म के वैदिक परंपरा के अंतर्गत यज्ञ के प्रारंभ में होने वाले वैदिक पाठ अथ पुरुष सूक्तम। ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात्, स भूमिं विश्वतो वृत्वा अत्यतिष्ठत् दशाङ्गुलम्। पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम्, उतामृतत्वस्य शानः यदन्येनातिरोहते, एतावानस्य महिमा अतो ज्यायागश्च पुरुषः। पादोऽस्य विश्वाभूतानि, त्रिपादस्यामृतं दिवे, त्रिपादोर्ध्वोदयत् पुरुषः। पादोऽस्येह भवात् पुनः, ततो विश्वं व्यक्रामत। शासनानशने अभे तस्माद्विराड जायत, विराजो अधि पुरुषः। स जातो अत्यलिप्यत, पश्चाद्भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतन्वत, वसन्तो अस्यासीदाज्यम्। ग्रीष्म इद्म शरद्धविः सप्तास्यासन् परिधयः, ते सप्त शमिधः कृताः। देवा यद्यज्ञम् तन्वानाः, अभग्रन् पुरुषम् पशुम्। तम् यज्ञम् बर्हिषि प्रोक्षन्, पुरुषम् जातमग्रतः। तेन देवा यजन्त साध्या ऋषयश्च ये, तस्माद्यज्ञात् सर्वहुतः। सम्भृतम् पृषदाद्यम् पशोगस्तागश्चक्रे वायव्यान्, आरण्यान् ग्राम्याश्च ये, तस्माद्यज्ञात् सर्वहुतः। पुरुष सामानि जज्ञिरे, छन्दागंसि जज्ञिरे, तस्मात् यजुस्तस्मादजायत, तस्मादस्वा अजायन्त। ये के च भयादतः गावः जज्ञिरे, तस्मात् तस्माज्जाता अजावयः। यत्पुरुषम् व्यदधुः कतिधा व्यकल्पयन्, मुखम् किमस्य कौ बाहो काव्योरोपादावुच्यते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः, पुरो तदस्य यद्वैश्यः
व्यागम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्रग्निश्च प्राणाद्वायुरजायत नाभ्यासेदन्तरिक्षम् सृष्णोद्यो समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार सक्रः प्रविद्वान् प्रदिशश्च तत्रः तमेवम् विद्वानमृतैः भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सचन्ते यत्र पूर्वे साध्यासन्ति देवाः अभ्यासम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधे तस्य त्वष्टाविदभद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृतैः भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा सन्वशे दृश्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्रम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ शान्ति शान्ति शान्तिः। अथ गुरुस्तोत्रम्। ॐ नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ चिन्मयम् व्यापि यत्सर्वम् त्रैलोक्यम् सचराचरम् तत्पदम् दर्शितम् येन तस्मै श्रीगुरुवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परम् ब्रह्म तस्मै श्रीगुरुवे नमः। त्वमेव माता च पिता त्वमेव बन्धोश्च सखा त्वमेव विद्या
श्री सद्गुरुनाथ महाराज की जय। अथ गणपत्य अथर्वशीर्षोपनिषत्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मे सत्यं वच्मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वतात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नला नीला नभः त्वं चत्वारि महात्मनानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो। गणादेन पूर्वमुच्चार्य वर्णादेन सदन्तरम् अनुस्वारः परतरः अर्धेन दुलसितं तारेण रिद्धम् एतत्तो मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः शेषा गणेश विद्या गणकर्ते निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पसुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायते यो नित्यं स योगे योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। अथ वैदिक आरती। ॐ राजाधिराजाय प्रशय्यशाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो दधातु
राजेनैके अमृतत्वमानशो परेण नाकम् निहितम् गुहायाम् विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतया शुद्धसत्त्वा ब्रह्मलोकेषु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे ग्रहणम् विपापम् परमेष्मभूतम् यत्पुण्डरीकम् पुरमध्यसर्गस्थम् तत्रापि दहरम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदानौश्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य य परस्य महेश्वरः न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वम् तस्य भासा सर्वमिदम् विभाति। प्रेम से बोलिए श्री पुरुषोत्तम नारायण भगवान की जय। ओम पूर्णमद पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो